सीतापदे राम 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 गोपिका जीवन स्मरण गोविंद गोविंद हर नम पार्वती पदे हर महादेव जय जानीकांत स्मरण जय जय राम राम हर नम पार्वती पदे हर महादेवा सिद्धि विनायक स्वामी की जय आंजनेय स्वामी की जय सद्गुरु महाराज की जय सकल साधु मंडली की जय श्री श्री भगवान बोधेंद्र स्वामी की जय प्रहलाद नारद पराशर पुंडरीक व्यास अम्बरीश शुक शौनक भीष्मदाल्प्यान् रुक्मांगद अर्जुन वसिष्ठ विभीषणादीन पुण्यानिमान परम बाहुदान स्मरामि ஸ்ரீயப்பதியான சீதாராமனுடைய பூர்ண அனுகிரக விசேஷத்தினால் நடந்து வரக்கூடிய ஸ்ரவணத்தில் இப்போ வந்து மூலப்பாராயணத்தில் 20வது தசமஸ்கந்தம் 20வது அத்தியாயம் 10வது ஸ்கந்தம் 20வது அத்தியாயத்தோடு பூர்த்தி பண்ணியிருக்கோம். இப்போ 21வது அத்தியாயம் வந்து பாராயணம் பண்ணலாம். ஸ்ரீமத் பாகவதே தசமஸ்கந்தே அது ஏகவிம்சாத்தியாயः ஸ்ரீசுகோவாச்ச இத்தம் சரத் ஸ்வச்சஜலம் பத்மாகர சுகந்தினா न्यवशत्व वायुनावादं सखो गोपालको अच्युतः कुसुमित वनराज शुष्मिभृङ्गे त्यजकुल कुष्ठ सरत्सरिन्महित्रं मधुपतिर् अवगाह्य चारयन् गाः सह पशुपाल बल सुगूच वेणुं तत्प्रजस्त्रिय आश्रित्य वेणुगीतं स्मरोदयम् आश्रित्य परोक्षं कृष्णस्य स्वसखिप्य अन्ववर्णयन् तत्वर्णयितुम् आरब्धः स्मरन्त्यः कृष्णचेष्टितं नाशगन् स्मरवेगेन विक्षिप्तमनसो नृप बर्हापीडं नडवरबभु कर्णयो कर्णिकारं बिभ्रद्वास खडगकविशं वैजयन्तीं च मालां रन्ध्रान् वेणोर् अदरसुतया पूरयन् गोपवृन्दैर्वृन्दारण्यं स्वपदरमणं प्राविशद्गीतकीर्तिः इति वेणुरपन् राजन् सर्वभूतमनोहरं श्रुत्वा व्रजस्त्रिय सर्वा वर्णयन्त्यो अविरेमिरे गोप्यूजुः अक्षन्वदां बलमिदं च न परं विदामः सख्य पशूननुविपेशय दुर्वयस्किः वक्त्रं व्रजेश सुदयोरनुवेण जुष्टं यैर्वा निवेदम् अनुरक्तकटाक्षमोक्षं चोदप्रबालबर्हस्तबकोत्पलाब्जं मालानुवृत्तं परिधान विचित्रवेशौ मध्ये विरेजदुरलं पशुपालगोष्ठ्यां रङ्गे यदा नडवरौ क्वच गायमानौ गोप्य किमाचरद्वयं कुशलं स्म वेणुर्तामोदरादरसुधामपि गोपिकानां भुङ्क्ते स्वयं यदवसिष्ठरसं हृदिन्यो शिष्यत्वचो अश्रुमुमुचुस्तरवो यदाद्यः वृन्दावनं सखिवो विधनोदि कीर्तिर् यद्देवहि सुदं पदाम्बुजं लब्धलक्ष्मी गोविन्दवेणुमनु मत्तमयूरनृत्यं प्रेक्ष्यात्रिसान्वरदान्यं समस्तसत्त्वं धन्यस्मूढमदयो अविहरिण्यहेदा यानन्तनन्दन नन्दनन्दनम् उपात्त विचित्रवेशम् आगण्य वेणुरणितं सह कृष्णसाराः भूजां तदुर्विरचितां प्रणयावलोकैः कृष्णं निरीक्ष्य वणितोत्सवं रूपशीलं श्रुत्वा च तत् वणितवेणुविचित्रगीतम् देव्यो विमानकथयः स्मरनुन्नसारा पश्यत् प्रसूनखबरा मुमुहुर्विनीव्यः गावश्च कृष्णमुखनिर्गतवेणुगीत पीयूषमुत्तपितकर्णपुटैः पिबन्त्यः शावाश्नुतस्तनपय कपला स्मतरस्तस्तुर्गोविन्दमात्मने तृषाश्रुकला स्पृशन्त्यः प्रायो बलाम्बविहगा मुनयो वनेऽस्मिन् कृष्णे क्षितं तदिदं कलवेणुगीतम् आरुह्य ये त्रिमभुजान् रुचिरप्रवालान् शृण्वन्त्यमीर्दृशो विगतान्यवाचः नद्यस्तदा तदुपदार्य मुकुन्दगीतं
आवर्त लक्षितमनोभक्नवेगाः आलिङ्गिनस्तगितमूर्मि भुजैर्मुरारिर्गृह्णन्ति पादयुगलं कमलोपहारः दृष्ट्वादपे व्रजपशुन्न सह रामगोपैः सञ्जारयन्तमणुवेन मुदीरयन्तं प्रेमप्रवृत्त उदित कुसुमावलीभिः सख्युर्व्यदत् स्वबभुषाम्बुद आदपत्रं पूर्णापुलिन्त्यः उरुगाय पदाब्जगाः श्रीकुङ्कुमेन दयितास्तनं मण्डितेन तत्तर्षणस्मररुचसतृणरूषितेन लिम्पन्त्य आननकुचेषु जहुस्तदादिम् हन्तायमत्रिरबल हरिदासवर्यो यद्रामकृष्णचरणस्पर्शप्रमोदः मानं तनोति सहगो गणयोस्तयोर्यत् पाणियसूयमसगन्तरं कन्दमूलैः गागोपगैरनुवनं नयदोरुदार वेणुस्पदैः कलपतिस्तनुभृत्सु सख्यः अस्पन्तनं गतिमदां पुलकस्तरूणां निर्योगपाशकृतलक्षणयोर्विचित्रम् एवं विधा भगवतो या वृन्दावनचारिणः वर्णयन्त्यो मिदो गोप्यः गिरिडस्तन्मयदां ययुः श्रीहरे नमः श्रीहरे नमः श्रीहरे नमः गोपिकात् जीवनस्मरणं गोविन्द गोविन्द अदत्वाविंशद्यः श्रीसुवाच हेमन्ते प्रथमे मासि नन्दव्रजकुमारिकाः जैरुर्हविष्यं मुञ्चाणः कात्यायन्यर्चनं व्रतम् आप्लुत्य आम्बसि कालिन्त्या जलान्ते चोदिते अरुणे कृत्वा प्रतिकृतिं देवीम् आनर्चुन्नृपशैगितिम् गन्धैर्मल्लीश्वरभिर्बलिभिर्धूपदीपकैः उच्चावचश्चोपहारैः प्रवालफलतण्डुलैः कात्यायनि महामाये महायोगिन्यधीश्वरी नन्दगोपसुतं देवी पदिं मे कुरुते नमः इति मन्त्रं जपन्त्यस्ताः पूजां चक्रुकुमारिकाः एवं मासं व्रतं चेरुः कुमार्या कृष्णचेतसः मत्रकालीं समानर्चुः भूयानन्तसुतपदिः ऊषस्युक्ताय गोत्रैः स्वैरन्योन्यं बद्धबाहवः कृष्णमुच्चै जहुर्यान्त्यः कालिन्त्यं स्नातुमन्वहं नद्यां कदाचित् आहत्य तीरे निक्षिप्य पूर्ववत् वासांसि कृष्णं गायन्त्यो विजह्रु सलिले मुदा भगवंस्तत् अभिप्रेत्य कृष्णो योगेश्वरेश्वरः वयस्यरावृतस्तत्र गतस्तत्कर्मसिद्धये तासां वासांसि उपादाय नीवमारुह्य सत्वरः असद्भिः प्रहसन् बालिः परिहासमुवाचः अत्रागत्य अबला कामं स्वं संवासप्रगृह्यताम् अत्रागत्य अबला कामं स्वं संवासप्रगृह्यतां सत्यं प्रवाणि नो नर्म यद्योऽयं रथकर्षिताः न मयोदितपूर्वं वा अन्तृतं तदिमे विदुः एकैकशपतिच्छत्वं सहैवोदसुमत्यमाः तस्य तत् क्ष्वेलितं दृष्ट्वा गोप्यप्रेमपरिप्लुताः व्रीडिता प्रेक्ष्य चान्योन्यं जातहास न निर्ययुः एवं प्रभृति गोविन्दे धर्मणाक्षिप्तचेतसः आखण्डमग्ना शीतोदे वेवमानस्तमब्रुवन् मानयम्बो कृतस्त्वां तु नन्दगोपसुतं प्रियम् जानीमो अङ्गव्रजश्लाघ्यं देहि वासांसि वेपिताः श्यामसुन्दर देदास्यः करवाम नवोदितं देहि वासांसि धर्मज्ञ नो चेत्राज्ञे प्रुवामहे श्रीभगवानुवाच भवद्यो यदि मे दास्यो मयोक्तं वा करिष्यते अत्रागत्य स्ववासांसि प्रदिच्छन्तु शुचिस्मिताः तदो जलाशयात् सर्वा तारिका शीतवेभिदाः पाणिभ्यां योनिमाच्छाद्य प्रोक्तेरु शीतकर्षिताः भगवानाहता वीक्ष्य शुद्धभावप्रसादितः स्कन्धे निधाय वासांसि प्रीतप्रोवाच सस्मितं यूयं विवस्त्रा यदवो तदव्रता जगाह तदु देवहेलनं भक्त्वाञ्जलिं मुद्युं
अवनुत्तये अहमहसः कृत्वा नमोदो वसनं प्रगृह्यताम् इत्युच्युतेनाभिहिता गुर्जाबला मत्वा विवस्त्राप्लवनं व्रतच्युतिं तत्पूर्तिकामास् तदशेषकर्मणां साक्षात्कृतं नेमुर् अवत्यमृक्यदः तस्तदा वरदा दृष्ट्वा भगवान् देवकीसुतः वासांसि ताप्य प्रायच्छत् करुणस्तेन दोषितः दृढं प्रणप्तास्त्रपया च हाविदाः प्रस्तोपिदा क्रीडनवच्चकारिताः वस्त्राणि चैव अपहृतानि यदाप्यमुं दानाप्यसूयन् प्रियसङ्गनिर्वृताः परिदाय स्ववासांसि भ्रष्टसङ्गम् असज्जिताः गृहीतचित्तानो चेलुस्तस्मिन् लज्जायितेक्षणाः तासां विज्ञाय भगवान् स्वपादस्पर्शगां यया धृतव्रतानां सङ्कल्पम् आहत आमोदरो अबलाः सङ्कल्पो विदितः साध्यो भवतीनां मदर्चनं मयानुमोदितत्सो असौ सत्यो भवितुमर्हति न मय्यावेशित दिव्यां कामकामाय कल्पते वर्जिता क्वदिता दाना प्रायो बीजाय उन्नेष्यते यादा बलव्रजं सित्ता वयेमा संरंस्यत क्षमाः यदुत्तुष्यद्वृतमिदं चेरुराद्यार्चनं सदीः श्रीसुकुवाच इत्यादिष्टा भगवता लब्धकामा कुमारिकाः ध्यायन्त्यस्तत्पदाम्बोजं कृच्छा निर्विशोर्वृजम् अदुगोभिः परिवृतो भगवान् देवकीसुतः वृन्दावनात् गतो दूरं चारयन् सह क्रजः निदाकार्कः दये दिग्मे छायाभिस्वाभिरात्मनः आदपत्रा इदान् वीक्ष्य त्रिमाणाः व्रजौकसः हे स्तोककृष्ण हे हंसो हे श्रीरामन् सुबलार्जुन विशालार्षभ तेजस्विन् देवप्रस्थ वरुदभ पश्येदैतान् महाभागान् परात्मैकान्तजीवितान् वादवर्षतपहिमान् सहन्तो वारयन्ति नः अहो येषां वरं जन्म सर्वप्राण्य उपजीवनं सुजनस्येव येषां वै विमुखा यान्ति नार्तिनः पत्रपुष्पफलश्चाया मूलबल्गलदारुभिः कन्दनिर्यासभस्मास्ति त्वक्महि कामान् विदन्वदे एतावत् जन्मसाफल्यं देहिनामिह देहिषु प्राणैरर्थदिया वाचा श्रेय एकाचरेत् सदा इति प्रवालस्तमः फलपुष्पदलोद्गरैः तरुणां नम्रशाखानां मध्येन यमुनां गतः तत्र गापाययित्वाव सुमृष्टा शीतलाश्रिया शिवाः तत्र गापाययित्वाव सुमृष्टा शीतला शिवाः ततो नृप स्वयं गोपाः कामं स्वादुपभुर्जलं तस्यावुपवने कामं चारयन्त पशुन् नृप कृष्णरामा उपागम्य श्रुतार्था इदमब्रुवन् श्रीहरे नमः श्रीहरे नमः श्रीहरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द अथ त्रयोविंशाध्यायः गोपवचुः राम राम महावीर्य कृष्णदुष्टनिबर्हण एषा वै बाधदे जोक्षुण्णस्तच्चान्तिं कर्तुमर्हतः श्रीसुकोवाच इति विज्ञापितो गोपैर्भगवान् देवकीसुतः भक्ताय विप्रभार्याय प्रसीदन्निदमब्रवीत् प्रयाददेवयजनं ब्राह्मणा ब्रह्मवादिनः सत्रमाङ्गिरसं नाम ह्यासदे स्वर्गकाम्यया तत्र गत्वा उदनं गोपा याचतास्मद् विसर्जिताः कीर्तयन्तो भगवत आर्यस्य मम चाभिधाम् इत्यादिष्टा भगवता गत्वा याचन्त दे तदा कृताञ्जलिपुडा विभ्रान् दण्डवत् पतिता भुवि हे भूमिदेवा शृणुत कृष्णस्यादेशकारिणः प्राप्तां जानीत भद्रं वो गोपान्नो रामचोदितान् कारश्चारयन्तौ आविदूर ओदनं रामच्युतौ वो लशदो बुभुक्षितौ तयोर्द्विजा ओदनम् अर्तिनोर्यदि श्रद्धा चवो यच्छत धर्मवित्तमाः दीक्षाया पशुसंस्थायाः सौत्रामण्याश्च सत्तमः अन्यत्र दीक्षितस्यापि नाम्नमस्नन् हि दुष्यति
इति ते भगवद्याञ्चां शृण्वन्तो अभिनशुश्रुवुः श्रुत्रासा भूरि कर्माणो बालिशा वृत्तमानिनः देशकालपृथग्द्रव्यं मन्त्रतन्त्रद्विजो अग्नयः देवता यजमानश्च षदुधर्मस्य मयन्मयः तं ब्रह्म परमं साक्षात् भगवन्तम् अधोक्षजं मनुष्यदृष्ट्या दुष्प्रज्ञा मर्त्यात्मानो न मेनिरे न ते यदोद्विधि प्रोचुरुः न नेदिच्च परन्दव गोपानिराशा प्रत्येत्ये तदोचु कृष्णरामयोः तत्तुपाकर्ण्य न भगवान् प्रहस्य जगदीश्वरः व्याजहार पुनर्गोपान् लश्रियां लौकिकीं गतिं मां ज्ञापयतपत्निभ्यः संसङ्गर्षणम् आगतम् दास्यन्ति काममन्नम्बः स्निग्धा मय्युषिता धिया तत्पाद पत्नीशालायां दुष्पासीना स्वलङ्कृताः नत्वाद्विजसदीर्गोपाः प्रश्रिता इदमब्रुवन् नमो वो विप्रपत्नीभ्यो निबोधत वचांसिनः इदो अविदूरे चरदा कृष्णे नेहेशिता वयं काश्चार्यन्नत्स गोपालिः स रामो दूरमागतः ववीक्षितस्य तस्यान्नं साणुगस्य प्रदीयतां श्रुत्वाच्युतमुपायातुं नित्यं तत् शृणोत्सुकाः तत्कदा क्षिप्तमनसो बभुवर्जातसम्प्रमाः चतुर्विधं बहुगुणम् अन्नमादाय भाजनिः अविशश्रुः प्रियं सर्वः समुद्रमिव निम्नगाः निषिध्यमाना पदिभिर्भ्रातृभिर्बन्धुभिः भगवद्युत्तमश्लोके दीर्घश्रुतदाशयाः यमुनोपवने अशोक नवपल्लवमण्डिते विचरन्तं मृदं गोभिः साक्रजं तत्रुषु स्त्रियः श्यामं हिरण्यबरिदिं वनमाल्यबर्ह तादु प्रवाळनडवेशमणुव्रदंसे विन्यस्तहस्तमितरेण दुनाणमब्जं कर्णोद्बलालककपोलम् उगाब्जहासं प्रायश्रुतप्रियतमोदयं कर्णभूरैर्यस्मिन् निम्नमनसस्तम् अधाक्षीरन्त्रैः अन्धप्रवेश्य सुचिरमपरिरभ्यतापं प्राक्त्यं यदा विमदयो विजहुर्नरेन्द्र तास्तदा त्यक्तसर्वाशः प्राप्त आत्मतितृक्षया विज्ञाया अखिलदृक्दृष्टा प्राह प्रहसिदाननः स्वागतं वो महाभाग आस्यतां करद्वाम किं यन्नो तितृक्षया प्राप्ता उपपन्नमिदं हि वः नन्वत्ता मयि कुर्वन्ति कुशला स्वार्थदर्शनाः अहैदुक्याव्यवहितां भक्तिमात्मप्रिये यथा प्राणबुद्धिमनस्वात्म दारावत्यतनादयः यत्सम्पर्कात् प्रिया आसंस् तदकोन्वपरप्रियः तद्यादेवयजनं पदयो वा द्विजादयः स्वसत्रं पारयिष्यन्ति युष्माभिर्गृहमेदिनः पत्न्यूजो मयैवं विभो अर्हति भवान् गदितुं रसंसं सत्यं गुरुष्व निगमं तपपादमूलं प्राप्ता वयं तुलसीधाम वदावसृष्टं केशैर्निवोढुम् अधिलङ्क्य समस्तबन्धून् गृह्णन्ति नो न पदय पितरौ सुधा वा न भ्रातृबन्धु सुहृद कुतयेव चान्ये तस्मात् भवद्प्रभदयो पतितात्मनां नो नान्या भवेत् गतिररिन्दम तद्विदेहि श्रीभगवानुवाच पदयो नाप्यसूयेरन् पितृभ्रातृसुहृदादयः लोकाश्च वो मयो भेद देवा अभ्यनुमन्वते न प्रीतये अनुरागाय अंगसंगो नृणामिह तन्मनो मयि युञ्चाना अचिरान् माम् अवाप्स्यत श्रीशुकोवाच युत्युक्ता त्वजपत्न्यस्ता यज्ञवाडं पुनर्गताः ते चाणसूयव स्वाभिः स्त्रीभिः सत्रमपारयन् तत्रैका वितृता भर्त्रा भगवन्तं यदा श्रुतो बहुह्य विजहु देहं कर्माणुबन्धनं भगवानपि गोविन्दस्तेनैवान्येन गोपकान् चतुर्विधेनाशयित्वा स्वयं च पुपुजे प्रभुः एवं लीला नरवपुर्नृलोकम् अनुशीलयन् रेमे गोपगोपीनां रमयन् रूपवाकृतैः अदानुस्मृत्य विप्रास्ते अन्वतप्यन् कृताकसः यत् विश्वेश्वरयोर्याञ्चान् अहन्म नृविडम्बयोः दृष्ट्वा स्त्रीनाम भगवति कृष्णे
भक्तिमलौकिकीम् आत्मानं च मया हीनम् अनुतप्ता व्यगर्हयन् दिग्जन्म न स्त्रीवृत्त विद्यां दिग्व्रतं दिग्बहुज्ञतां दिक्कुलं दिक्क्रियादाक्ष्यं विमुखा ये त्वदोक्षजे नूनं भगवतो माया योगिनामभिमोहिनी यद्वयं गुरवो नॄणां स्वार्थे मुह्यामहे त्वद्विजाः अहो पश्यत नारीणाम् अभिकृष्णे जगद्गुरौ दुरन्तभावं यो अविद्यन् मृत्युपाषान् गृहाभिधान् नासान्त्वजाति संस्कारो न निवासो गुरावपि न तपो नात्ममीमांसा न शौचं न क्रियाशुभः अदाभिह्युत्तमश्लोके कृष्णे योगेश्वरेश्वरे भक्तिदृढा न चास्माकं संस्कारादि मदामपि ननु स्वार्थविमूढानां प्रमत्तानां गृहे हया अहो न स्मारयामास वाक्यै सदां गतिः अन्यदा पूर्णकामस्य कैवल्यात्याशिषां पदेः ईषितव्ये किमस्माभिरीशस्यैतत् विडम्बनं हित्वान्यान् मजदेयं श्रीपादस्पर्शाशया सकृत् आत्मदोष अपवर्गेन तत्याञ्च जनमोहिनी देशकालपृथक्द्रव्यं मन्त्रतन्त्रतन्त्रतृद्विजो अग्नयः देवता यजमानश्च क्रतुर्धर्मश्च यन्मयः स एष भगवान् साक्षात् विष्णुर्योगेश्वरेश्वरः जादो यदुष्यदि अशृण्म ह्यभिमूढा न विद्महे अहो वयं धन्यतमा येषां नस्तादृशी स्त्रियः भक्त्या यासां मतिर्जाता अस्माकं निश्चला हरो नमस्तुभ्यं भगवते कृष्णाय अकुण्ठमेधसे यन्माया मोहितधियो प्रमामकर्मवत्मसु स वै न आद्यपुरुषः स्वमाया मोहितात्मनाम् अभिज्ञाता अनुभावानां शन्तमर्हत्यतिक्रमम् इति स्वाहम् अनुस्मृत्य कृष्णेदे कृतहेलनः चतुर्क्षवो अभ्यच्युतयोः कंसात् बीदा न चाचलन् श्री हरे नमः श्री हरे नमः शरण गोपिका जीवन स्मरण गोविंद गोविंद अथ चतुर्विंशाध्यायः श्रीशुकोवाच भगवानपि तत्रैव बलदेवेन संयुतः अवश्यं निवसन् गोपान् इन्द्रियाः कृतोद्यमान् तदभिज्ञो अपि भगवान् सर्वात्मा सर्वदर्शनः प्रश्रया वणदो अपृच्छत् वृत्तानन्दपुरोगमान् हत्यतां मे पितक्को अयं सम्भ्रमोव उपागतः किं फलं कस्य चोत्तेषः केन वा साध्यते मघः एतद्ब्रूहि महान् कामो मह्यं शुश्रूषवे पितः न हि गव्यं हि साधूनां कृत्यं सर्वात्मनामिह अस्त्यस्मपरदृष्टीनाम् अमित्रो दास्त विद्विषाम् उदासीनो अरिवत् वर्ज्यम् आत्मवत् सुहृदुच्यते ज्ञात्वा अज्ञात्वा च कर्माणि हि जनो अयम् अनुतिष्ठति विदुषः कर्मसिद्धिः स्यात् तदा न विदुषो भवेत् तत्र तावत् क्रियायोः भवतां किं विचारितः अथवा लौकिकस्तन्मे पृच्छतः साधुपन्यतां नन्द उवाच वर्जन्यो भगवानिन्द्रो मेघास्तस्य आत्ममूर्तयः ते अभिवर्षन्ति भूतानां प्रेरणं जीवनं पयः तं तादवयमन्ये च वार्मुचां पदिमीश्वरं द्रव्यस्तत्रेतसा सित् यशन्ते कृतिभिर्नराः तच्चेषणोपजीवन्ति त्रिवर्गफलहेतवे पुंसां पुरुषकाराणां पर्जन्यफलभावनः य एवं विसृजेत् धर्मं पारम्पर्यागतं नरः कामान् लोभात् भयात् द्वेषात् स वै नाप्नोति शोभनम् श्रीशुकोवाच वशोनिशं नन्दस्य तदां येषां व्रजौकसां इन्द्रायमन्यं जनयन् पितरं प्राह केशवः श्रीभगवानुवाच कर्मणा जायते जन्तुः कर्मणैव विलीयते सुखं दुःखं भयं क्षेमं कर्मणैवाभिपद्यते अस्ति चेदीश्वरः कश्चित् बलरूप्यान्यकर्मणां कर्तारं भजतो स्वाभिनः
जहर्तुः प्रबृहि सह किमिन्द्रेणेह बोधानम स्वस्वकर्म अनुवर्तिनाम् अनिशेनाञ्जदा कर्तुम स्वभावविहितं नृणाम् स्वभावतन्त्रो हि जनः स्वभावम् अनुवर्तते स्वभावस्तम् इदं सर्वं सदेवासुरमानुषं देहानोच्चावचाञ्जन्तुः प्राप्तोत्सृजति कर्मणा शत्रुमित्रमुदासीनः कर्मैव गुरुरीश्वरः तस्मात् सम्भोजयत्तु कर्म स्वभावस्थः स्वकर्मकृत् अञ्जसा येन वर्तेत तदेवास्य हि दैवतम् आजीव्यैकतरं भावं यस्त्वन्यमुपजीवति न तस्मात् विन्तते क्षेमं जारं नार्यसति यथा वर्तेत ब्रह्मणा विप्रराजन्यो रक्षया भुवः वैश्यस्त्ववार्तयः जीवेच्छूत्रस्तत्त्वजसेवया ऋषिवाणिज्य गोरक्षा कुसीदं दुर्यमुच्यते वार्ता चतुर्विधा तत्र वयं गोवृत्तयो अनिशम् सत्वं रजस्तमैधिः स्थित्युत्पत्त्यान्तहेतवः रजसोत्पत्त्यते विश्वमन्योन्यम विविधं जगत् रजसा शोधिता मेघः वर्षन्त्याम्बूनि सर्वतः रजस्तैर्येव सिद्ध्यन्ति महेन्द्र किं करिष्यति ननः पुरो जनपदा न राम न गृहा वयं नित्यं वनोगसस्ताद् वनशैलनिवासिनः तस्माद्गवाम ब्राह्मणानाम् अत्रश्चारप्यतां मघः य इन्द्रयाः संवारस्तैरयं सात्यतां मघः पश्यन्तां विविधा भागाः सोमान्ता पायसादयः संज्ञाबूभ शष्कुल्यः सर्वदोहश्च गृह्यतां होयन्ताम् अग्नयः सम्यक् ब्राह्मणे ब्रह्मवादिभिः अन्नं बहुविधं देव्यो तेजं वो दक्षिणाः अन्यप्यश्चाश्वचाण्डाल पदिदेव्यो यदार्हतः यवसं च गवां तत्त्वा गिरयं तेदां बलिः स्वलङ्कृता भक्तवन्तः स्फणिलिप्तः सुवाससः प्रदक्षिणं च कुरुतः गोपिप्राणलपर्वतान् एतन्मम मदन्ताद् क्रियतां यदि रोचते अयं गो ब्राह्मणात्रीणां स्मह्यं च तयिदो मगः श्रीसुवाच कालात्मना भगवता शक्रदर्पं जिगांसदा प्रोक्तं निशम्यनन्दात्यः सात्मकृष्णन्त सतत्वचः तदाच्च व्यदतुः सर्वं यदाह मधुसूदनः वाचयित्वा स्वस्तेनं तद्रव्येण गिरित्विजान् उपहृत्य बलिन् सर्वान् आकृता स्वयवसं गवां गोदनानि पुरस्कृत्य गिरिं चक्रु प्रदक्षिणम् अणुद्युक्तानि देचारुह्य स्वलङ्कृताः गोप्यश्च कृष्णवीद्यानि गायन्त्यः सत्पिजाशिषः कृष्णस्य अन्यतमं ग्रोपं गोपविश्रम्भणं गतः शैलास्मेति ब्रुवन् भूरिः बलिमादत्त बृहत्प्रभुः तस्मै नमो व्रजनिः सकचक्रः आत्मना आत्मने अहो पश्यत शैलो अहो गुरुभिनो अनुग्रहं जदात् येषो अवजानतो मर्त्यान् कामरूपी वनौकसः हन्ति ह्यस्मै नमस्यामः शर्मणे आत्मनो गवाम् इत्यत्रैकोद्विजमगं वासुदेव प्रणोदिताः यदा विदाय ते गोवः सह कृष्णा व्रजं जयुः श्रीहरे नमः श्रीहरे नमः श्रीहरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द अथ पञ्चविंशोऽध्यायः श्रीसुवाच इन्द्रस्तदात्मनभूजां विज्ञाय विहदां नृप गोप्यप्य कृष्णनादिभ्यः नन्दादिभ्यश्च कोपसः गणं साम्वर्तकं नाम मेघाणां चान्धकारिणाम् इन्द्रः प्राचोदयत् कृतो वाक्यं चाहेशमान्वित अहो श्रीमदमाहात्म्यं गोपाणां कारणौकसां कृष्णमत्यमुपाश्रित्य ये चक्रुत देवहेरणं यदा तृणे कर्ममयैः कृतिभिर्नाम नौनिभैः विद्यामान् वीक्षिकीं हित्वा तितिर्षन्ति भवार्णवं वाचालं बालिशं स्तप्तमग्न्यं पण्डितमानिनं कृष्णं मध्यमुपाश्रित्य गोवा मे चक्रुरप्रियम् येषां श्रिया बलिप्तानां कृष्णेन आत्मायितात्मनां दृढतः श्रीमदस्तम्भं पशुन् नयदः संशयम् अहं च ऐरावदं नागमारुह्याणुं व्रजे व्रजम्
मरुद्गणैर् महावीर्य नन्दगोष्ठजिघांसया शिशुवाच इत्थम् अहमदाज्ञाप्तो मेघः निर्मुक्तमन्तरः नन्दगोकुलमासारैः पीडयामासु रोजसा विद्योदमाना विद्युद्भिः स्तनन्तः स्तनयुक्तभिः तीव्रैर्मरुद्गणैर्नुन्ना गौरुषुरजनषड्गराः स्थूला वर्षधरः मुञ्चत् स्वप्रेष्वभिक्ष्णसः जलोगिः प्लाव्यमानः मूर्ना दृश्यते नदोन्नतम् अत्यासारादिवादेनः पशवो जातवेपणाः गोपागोप्यश्च सीतार्थः गोविन्दं शरणं ययुः शिरस्सुतांश्च कायेन प्रत्याद्यासारपीडितः वेपमाना भगवद पादमूलमुपाययुः कृष्ण कृष्ण महाभाग त्वन्नादं गोकुलं प्रभो त्रादुमर्हसि देवान् नः कुपितात् भक्तवत्सल शिलावर्षनिवादेन हन्यमाणमचेदनं निरीक्ष्य भगवान् मेने कुपितेन्द्रकृतं हरिः आवर्त्यत्तोल्पणं वर्षम् अधिवादं शिलामयं स्वयाहे विहदे अस्माभिरिन्द्रो नाशाय वर्षति तत्र प्रतिविधिं सम्यक् आत्मयोगेन साधये लोकेशमानिनां मौढ्यात् हरिष्ये श्रीमतं तमः न हि सद्भावयुक्तानां सुराणाम् ईशविस्मयः मत्वा असदां मानभङ्गः प्रशमायोपकल्पते तस्मात् मच्चरणं गोष्ठं मन्नादं गोपाय स्वात्मयोगेन सोऽयं मे व्रत आहितः युक्तिद्वैकेन हस्तेन कृत्वा गोवर्तनाचलं तदारलीलया कृष्ण छत्राहम् इव बालकः अदाह भगवान् गोपान् हे अम्बताद व्रजौकसः यदोपजोषं विशद गिरिकर्तं सहोदनः नत्रास इहवक्कार्यो मत्हस्तात्रि निवादने वादवर्षभयेनालं तत्राणं विहितं हिनवः तदा निर्विविशुर्गर्दं कृष्णास्वासितमानसाः यदावकाशं सदनः सव्रजा गोसोपजीविनः श्रोत्रव्यदां सुखापेक्षां हित्वा दैन व्रजवासिभिः वीक्ष्यमाणो तदा वर्त्रिं शब्दहं नाचलत् पदात् कृष्णयोगानुभावं तं निशाम्येन्द्र अधिविस्मितः निस्तम्भभ्रष्टसङ्कल्पः स्वान्मेघान् संयवारयत् कं व्यप्रमुदितादित्यं वादवर्षं च दारुणम् निशाम्योपरतं गोपान् गोवर्तनतरो अब्रवीत् निर्यादत्यजतत्रासं गोपासस्त्रीतनार्भकाः उपारतं पादवर्षं युधप्रायाश्च निम्नकाः ततस्ते निर्ययुर्गोपाः स्वं आदाय गोदनं सखडोपकरणं श्रीबालस्तविराशनिः भगवानभितं शैलं स्वस्थाने पूर्ववत् प्रभुः पश्यतां सर्वभूतानां स्थापयामास लीलया तं प्रेम वेगान् निभृता व्रजौकसो यदा समेयु परिरम्भणादिभिः गोप्यस्य सस्नेहम् अपूजयन्मुदा तत्यक्षदाद्भिर्युजो सदाशिषः यशोदारोहिणीनन्तो रामश्च परिणाम्बरः कृष्णमालिङ्क्य युजुर् आशिषस्नेहगादरः दिवि देवगणा साध्य चित्तगन्धर्वचारणः दुष्टपुर्मुमुचस्तुष्टः पुष्पवर्षाणि पार्थिव सङ्गतुन्दुभयोनेदुर्दिवि देव प्रणोदितः जहुर्गन्धर्वपदय तुम्बुरुप्रमुखार्व तदोऽनुरक्तै पशुभै परिश्रितो राजन् सगोष्ठं सबलो अवृजत् हरिः तदा विधान् यस्य कृतानि गोपिका गायन्ते येयुर्मुदिता हृदि स्पृशः श्री हरे नमः श्री हरे नमः श्री हरे नमः गोपिका जीवन स्मरण गोविंद गोविंद श्री हरे नमः श्री हरे नमः श्री हरे नमः गोपिका जीवन स्मरण गोविंद गोविंद अथ षट्विंशोऽध्यायः श्रीशुकोवाच एवं विधानि कर्माणि गोपाकृष्णस्य वीक्षते अदत्वेद्य विदप्रोचुः समप्यद्य सुविस्मितः बालकस्य यदेतानि कर्माण्यद्भुतानि वै कथमर्हत्यसौ जन्म ग्राम्येषु आत्मजिगुप्सितं च शब्दहायनो बालः
हरेनैकेन लीलया कदं पिप्रत् गिरिवरं पुष्करं गजराडिव दोघेनामिलिदत्ताक्षेण बोधनाया महोजसः पीतस्तनसः प्राणिः कालेनेव वयस्तनोः हिन्वद अधशयाणस्य मास्यस्य चरण उदक् अणु अवदत्त विपर्यस्तं द्रुततः प्रपदाहदं येगहायन आसिनुः ह्रियमाण विहायसा दैत्येन यस्तृणावर्तम् अहण्ड खण्डग्रहादुरं क्वचित् हय्यङ्गवस्तैन्ये मात्रावत् उलुकले गच्छन् अर्जुनयोर्मध्ये बाहुभ्यां दावपादयत् वने सञ्चारयन् वत्सान् सराम बालकैर्वृतः अन्तुकामं वहं दोर्भ्यां मुखदो हरिम् अपाडयत् वत्सेषु वत्सरूपेण प्रविशन्तं जिगांसया हत्वः न्यपादयत्तेन कवित्तानि च लीलया हत्वा रासपदैतेयं तद्बन्धुंश्च बलान्वितः चक्रे तालवनं क्षेमं परिपक्वबलान्वितं प्रलम्बं घादयित्वक्रं बलेन बलशालिना अमोचयन् वृषभसुन् गोवंश्चारयन् भक्ष्णितः आशीविशतमाहिन्त्रं तमिद्वा विमुतं हृदत् प्रसह्योत्पास्य यमुनां चक्रे सुव निर्विशोदकां दस्ते च चाणराहास्मिन् सर्वेषां नो वृजौगसां नन्ददे तनये अस्मासु तस्याम् औत्पत्तिः कथं क्व शब्दहायनो बालः क्व महात्रि विदारणं ततो न जायते शङ्ग रचनाद तवात्मजे नन्द उवाच श्रूयतां मे वचो गोपा येदु शङ्क च वो अर्भके येनं कुमारमुद्दिश्य गर्गो मे यदुवाचः वर्णास्त्रय किलास्त्यासन् कृष्णदुः अणुयुगं तनुः शुक्लः रक्तस्तदा पीडः इदानीं कृष्णतां गतः प्रागयं वसुदेवस्म्यः क्वचिज्जातस्तवात्मजः वासुदेव इति श्रीमान् अभिज्ञः सम्प्रचक्षते बहूनि सन्ति नामानि रूपाणि च सुतस्यते गुणकर्माणि तान्यहं वेद नो जनाः एष वत्सय आदास्यत् गोपगोकुलनन्दनः अनेन सर्वदुर्गाणि यूयमञ्जस्तरिष्यत पुराणेन व्रजपदे साधवो तस्य पीडिताः अराजके रक्ष्यमाणः जिज्ञोतस्युन् समेदिताः ये एतस्मिन् महाभागा प्रीतिं कुर्वन्ति मानवाः नारयो अभिभवन्त्येतान् विष्णुभक्षाणि वासुराः तस्मान्नन्तकुमारो अयं नारायणसमो गुणैः श्रिया कीर्त्यनुभावेन तत्कर्मसु न विस्मयः इत्यर्थमाम समादिश्य गर्गे च स्वगृहं गते मन्ये नारायणस्यांसं कृष्णम् अक्लिष्टकारिणम् इति नन्दवच श्रुत्वा गर्गगीतं व्रजौकसः दृष्टश्रुतानुभावास्ते कृष्णस्यामिततेजसः मुदिता नन्दमाणज्युः कृष्णं च गतविस्मयाः देवे वर्षति यज्ञविप्लवरुषा रजा अस्मवर्षानिलैः सीदत्पालपशुस्त्री आत्मशरणं दृष्ट्वानुकम्यो उत्स्मयन् उत्पाद्यैककरेण शैलमबलो लीलोच्छिलीन्द्रं यथा पिप्रत् गोष्ठमवान् महेन्द्रं मदपित् प्रियान् इन्द्रो गवाम् श्री हरे नमः श्री हरि नमः गोपी अर्जुन स्मरण गोविंद गोविंद। अथ सप्तविंशोऽध्यायः। श्रीसुवाच गोवर्त्रे तृते शैल आसारात् रक्षिते व्रजे गोलोकात्ताव्रजत् कृष्णं सुरभिः शक्रयेव च विविक्तोपसङ्गम्य प्रीडितकृतहेलनः तस्पर्शः पादयोरेनं किरीटेनार्कवर्चसा दृष्टश्रुतानुभावो अस्य कृष्णस्यामिततेजसः नष्टत्रिलोकेशमद इन्द्र आह कृताञ्जलिः। इन्द्र उवाच विशुद्धसत्त्वं तपदामशान्तं तपोमयं त्वस्तरजस्तमस्कं मायामयोऽयं गुणसम्प्रवाहो न विद्यते ते अग्रहणानुबन्तः कुतो न तद्धेदव हि सत्कृता लोपादयो ये
अबुदलिङ्गभावाः तथापि दण्डं भगवान् पिबत्ति धर्मस्य गुप्तिः कलनिग्रहाय पिता सूरस्त्वं जगदाम् अधीशो दुरत्ययकाल उदात्तदण्डः हिताय स्वेच्छादनुभिः समीहसे मानं विदन्वन् जगदीशमानिनां ये मत्पिताज्ञा जगदीशमानिनस्त्वां वीक्ष्यकाले अभयमाशु तन्मदम् हित्वाद्यमार्गं प्रभजन्त्यपस्मया ईहा कलानाम् अभिदे अनुशासनं सत्वम् अमैश्वर्यम् अदप्लुतस्य हृदाकसस्ते अभिदुष प्रभावं शन्तं प्रभो अदार्कसि मूढचेतसो वैवं पुनर्भून् मदिरीश मे असदि दवावदारो अयमदोक्षजेः स्वयंवराणाम् उरुभारजन्मनां चतुर्पदीनाम् अभवाय देव भवाय युष्मत् चरणानुवर्तिनां नमस्तुभ्यं भगवते पुरुषाय महात्मने वासुदेवाय कृष्णाय सत्वदां पदये नमः सच्चन्दोपात्तदेहाय विशुद्धज्ञानमूर्तये सर्वस्मै सर्वबीजाय सर्वभूतात्मने नमः मयेदं भगवन् नाशयासार वायुभिः चेष्टितं विहिते यज्ञे मानिना तीव्रमन्युना त्वयेष अनुगृहीतो अस्मि त्वस्तस्तम्भो वृतोद्यमः ईश्वरं गुरुमात्मानं त्वामहं शरणं गतः श्रीशुवाच एवं संकीर्तितः कृष्णो महोन भगवानमुं मेघगम्भीरया वाचा प्रहसन् इदमब्रवीत् श्रीभगवान् उवाच मया दे अहारि भगवन् मघभङ्ग अनुगृह्णता मदनस्मृतये नित्यं मत्तस्केन्द्र श्रिया पुरुषं मामैश्वर्य श्रीमदान्तो दण्डपाणिं न पश्यति तं प्रंशयामि सम्बद्ध्य यस्य चेच्छाम्यनुग्रहं कं यदां शक्रपत्रं वः क्रियतां मे अनुशासनं स्त्रीयतम स्वाधिकारेषु युक्तर्वै स्तम्भवर्जितैः अदाह सुरभिः कृष्णम् अभिवन्द्य मनस्विनी स्वसन्तानिरुपमन्त्र्य गोपरूपिणम् ईश्वरं सुरभिरुवाच कृष्णकृष्णमहायोगिन् विश्वात्मन् विश्वसम्भव भवदा लोकनादेन सनाद वयमच्युत त्वं न परमहं दैवं त्वं न इन्द्रो जगत्पदे भवाय भव गो विप्र देवानां ये च साधवः इन्द्रः नत्वा अभिषेक्ष्यामो ब्रह्मणा नोदिता वयम् अवतीर्णो असि विश्वात्मन् भूमिर्भारापणुत्तये श्रीशुवाच एवं कृष्णम् उपामन्त्र्य सुरभि पयसा आत्मनः जलिराकाशगङ्गाया ऐरावद करोत्रुदैः इन्द्रसुरशिभिः साकं नोदितो देवमातृभिः अप्यसिञ्चतु दासार्हं गोविन्द इति चाप्यदात् तत्र गतस्तुम्बुरनारदादयो गन्धर्वविद्याधरसिद्धचारणः जहुर्यशो लोकमलापहं हरिः सुराङ्गना संनन्दुर्मुदान्वितः तं दुष्टुर्देवनिकाय केतवोः यवाकिरं चात्पुत पुष्पवृष्टिभिः लोका परं निर्विधिम् आप्नुवंस्त्रयो तावस्तदा कामणयन् वयोत्रुताम् नानारसौगा सरिदो वृक्षान् आसन मधुस्रवाः अकुष्ठपच्चौषधियो गिरियोः अभिप्रत् उन्मणिन् कृष्णे अभिक्षिप्त एतानि सत्त्वानि गुणनन्तन निर्वैराण्य अपमस्ताद क्रूराञ्जवि निसर्गतः इति गोकुलपतिं गोविन्दम् अभिषिच्येत् सः अनुज्ञातो ययौ शक्रो मृदो देवादिभिर्दिवम् श्रीहरे नमः श्री नमः गोपिकाजीवनस्मरणं गोविन्द गोविन्द अदा अष्टां सद्यः श्रीसुवाच एकादश्यां निराहारः समप्यच्च जनार्दनं स्नादम् अन्तस्तु कालिन्द्यः द्वादश्यां जलमाविशत् तं गृहीत्वा नयद्भृद्यो वर्णस्यासुरो अन्तिकम् अभिज्ञाय आसुरीं वेलां प्रविष्टमुदकं जिनुषि
चुकृशस् तम् अवश्यन्तः कृष्णं रामेति गोपिकाः भगवंस्तत्तोपश्रुत्य पितरं वरुणाहृतम् तदन्तिकं गदो राजन् स्वानम् अवयदो विभुः प्राप्तं वीक्ष्य ऋषिकेशं लोकपाल सपर्यया महद्या भोजयित्वाह तद्दर्शनमहोत्सवः वर्णवाच अद्य मे निवृतो देहो अद्यैवार्थहादिगतप्रभो तत्पादवाचो भगवन् अवाबुः पारमात्मनः नमस्तुभ्यं भगवते ब्रह्मणे परमात्मने न यत्र श्रूयते मायः लोकसृष्टिविकल्पना अजानता मामकेन मूढेन आगाद्य वेदिना आनिद अयं तव पिता तत् भवान् श्रन्तुमर्हति ममाप्यनुग्रहं कृष्ण कर्तुमर्हस्याशेषतृक् गोविन्द नियतां येष पिता दे पितृवत्सल एवं श्रीसुवाच एवं प्रसादित कृष्ण भगवान् ईश्वरेश्वरः आदायागात् स्वपितरं बन्धूनां चावहन् पदमुदं नन्दस्थितीन्द्रियं दृष्ट्वा लोकपालमहोदयं कृष्ण च सन्निधिं तेषां ज्ञादिभ्यः विस्मितो अब्रवीत् दे औत्सुक्यदियो राजन् मध्वः गोपास्तमीश्वरम् अविनः स्पगतिं सूक्ष्मम् उपादास्यदीश्वरः इति स्वानं च भगवान् विज्ञाय अखिलतृक् स्वयं सङ्कल्पसिद्धये तेषां कृपयैदत्त अचिन्तयत् जनो वै लोक एतस्मिन् अविद्याकामकर्मभिः उच्चावचासु वदिषु न वेद उच्चावचासु गतिषु न वेद स्वां पदिं ब्रह्मन् इति सञ्चिन्त्य भगवान् महाकारुणिको हरिः दर्शयामास लोकः स्वं गोपानां तमसः परं सत्यं ज्ञानम् अनन्तं यत् ब्रह्मज्योतिः सनातनं यत् पश्यन्ति मुनयो गुणमाये समाहितः ते तु ब्रह्महृदं नीता मक्ष्णाकृष्णेन शत्रुतः तत्र ब्रह्मणो लोकम् यत्र क्रूर अब्जघातपुरा नन्दातयस्ततं दृष्ट्वा परमानन्दनिर्वृतः कृष्णं च तत्र छन्दोभिः स्तूयमानं सुविस्मिताः श्रीहरे नमः श्रीहरे नमः श्रीहरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द